गोपिका जीवनस्मरणं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं तृतीयस्कन्धः सप्तदशोऽध्यायः। मैत्रेय उवाच निशम्यात्मभुवा गीतं कारणं शङ्कयोजिताः ततः सर्वे न्यवर्तन्त त्रिधिवाय दिवौकसः दितिस्तु भर्तुरादेशाद् अपत्यपरिशङ्किनी पूर्णे वर्षशते साध्वी पुत्रौ प्रसुषुवेयमो उत्पाता बहवस्तत्र निपेतुर्जायमानयोः दिवि भुव्यन्तरिक्षे च लोकस्योर्वुभयावहाः सहाचलाबुवश्चेलुः दिशः सर्वाः प्रज्वलुः सोल्काश्चाशनयः पेतुः केतवश्चार्तिहेतवः ववौ वायुसुधुस्पर्शः पूत्कारान्यीरयन्मुहुः उन्मूलयन्नगपतिं वात्यानीको रजोध्वजः उद्धः सत्तरिधम्बोध घटया नष्टभागने व्योम्नि प्रविष्टतमसा न स्म व्यादृश्यते पदम् चुक्रोशविमना वार्धिः उधुर्मिः क्षुभितोधरः सोदपानाश्च सरितः चुक्षुभुः शुष्कपङ्कजाः मुहुः परिदयो भुवन् सराह्वो शशिसूर्ययोः निर्घाता रतनिर्ह्राधा विवरेभ्यः प्रजज्ञिरे अन्तर्ग्रामेषु मुखतो वमन्त्यो वह्निमुल्बनं शृगालोलूकटङ्कारैः प्रणेधुरशिवं शिवाः सङ्गीतवध्रोतनवध्ये उन्नमय्य शिरोधरां व्यमुञ्चन् विविधा वाचो ग्रामसिंहास्ततस्ततः कराश्च कर्कशैः क्षत्तः कुरैर्घ्नन्तो धरातलं कार्काररभसा मत्ताः पर्यधावन्वरोतशः रुदन्तो रासभद्रस्ता नीडादुदपतन् खगाः गोशेरन्ये च पशवः शकृन्मूत्रम् अकुर्वत गावोऽत्र सन् असृग्धोहाः तोयधाः पूयवर्षिणः व्यरुधन् देवलिङ्गानि द्रुमाः पेतोर्विनानिलं ग्रहान् पुण्यतमानन्ये भगनांश्चापि दीपिताः अतिचेरुर्वक्रगत्या युयुतुश्च परस्परं दृष्ट्वान्यांश्च महोत्पातान् अतत्तत्त्वविदः प्रजाः ब्रह्मपुत्रान् ऋते भीता मेनिरे विश्वसम्प्लवम् दौवादितैध्यौ सहसा व्यज्यमानात्मपौरुषौ ववृद्धा श्मसारेण कायेनाद्रिपति इव दिवि स्पृशौ हेमकिरीटकोटिभिः निरुद्धकाष्ठौ स्फुरधङ्गदाभुजौ गां कम्पयन्तौ चरणैः पदे पदे कठ्यासु काञ्च्यार्घमतीत्यतस्ततुः प्रजापतिर्नाम तयोरकार्षीद् यः प्राक् स्वदेहाद्यमयोरजायत तं वै हिरण्यकशिपुं विदुः प्रजाः यं तं हिरण्याक्षमसूतसाग्रतः चक्रे हिरण्यकशिपोर्दोर्भ्यां ब्रह्मवरेण च वशे सपालान् लोकान् त्रीन् अकुतो मृत्युरुद्धतः हिरण्याक्षो अनुजस्तस्य प्रियः प्रीतिकृधन्वहं गदापाणिर्दिवं यातो युयुत्सुर्मृगयन् रणं
तं वीक्ष्य दुःसहजवं रणत्काञ्चननूपुरं वैजयन्त्यास्रजाजुष्टं अंसन्यस्तमहागदं मनोवीर्यवरोत्सिक्तम् असृण्यम् अकुतो भयं भीतानिलिल्गिरे देवाः तार्क्ष्यत्रस्ता इवाहयः स वै तिरोहितान् दृष्ट्वा महसा स्वेन दैत्यराट् सेन्द्रान् देवगणाङ्क्षीभान् अपश्यन् व्यनदद्भृशं ततो निवृत्तः क्रीडिष्यन् गम्भीरं भीमनिस्वनं विजगागे महासत्त्वो वार्धिं मत्त इव द्विपः तस्मिन् प्रविष्टे वरुणस्य सैनिका यादोघना सन्नदीयः साध्वसाः आहन्यमानापि तस्य वर्चसा प्रदर्शिता दूरतरं प्रदुद्रुवुः स वर्षभूकान् उददौ महाबलः चरन्महोर्मीन् श्वसनेरितान् मुहुः मौर्व्याभिजग्ने गदया विभावरीम् आसेदिवांस्तातपुरीं प्रचेतसः तत्रोपलभ्यासुरलोकपालकं यादोगणानां ऋषभं प्रचेतसं स्मयन् प्रलब्धुं प्रणिपत्य नीचवत् जगाधमेध्यधिराजसंयुगम् त्वं लोकपालो अतिपतिर्बृहच्छ्रवा वीर्यापगो दुर्मदवीरमानिनां विजित्य लोके अखिल दैत्यदानवान् यद्राजसूयेन पुरायजत्प्रभो स एवमुत्सिक्तमदेन विद्विषा दृढं प्रलब्धो भगवान् अपाम्पतिः रोषं समुत्तं शमयन् स्वया धिया व्यवोचधङ्गोपशमं गता वयं पश्यामि नान्यं पुरुषात् पुरातनाद् यः संयुगे त्वां रणमार्गकोविदम् आराधयिष्यत्यसुरर्षभेहितं मनस्विनोऽयं घृणते भवादृशाः तं वीरमारादभिपत्य विस्मयः शयिष्यसे वीरशये स्वभिर्वृतः यस्त्वद्विधानामसतां प्रशान्तये रूपाणि धत्ते सदनुग्रहेच्छया। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षदिग्विजये सप्तदशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।